नमस्कार, मी पंडित दिनेश उपासनी गुरुजी. सर्व प्रकारचे धार्मिक विधी एवं ज्योतिष संपर्क 9869628652. श्रीमद भगवद्गीता पहिला अध्याय. धृतराष्ट्र उवाच. धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय. संजय उवाच. दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्. पश्यैतां पाण्डुपुत्राणामाचार्या महतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता. अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटस्य द्रुपदस्य महारथाः. दृष्टकेतुश्चेकितानः काशिराजस्य वीर्यवान् पुरजित्कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः. युधामन्यस्य विक्रान्त उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयास्य सर्व एव महारथाः. अस्माकं तु विशिष्टाये तन्निबोधद्विजोत्तमा नायका मम सैन्यस्य सञ्जार्थं तान् ब्रवीमि ते. भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वत्थामा विकर्णस्य संवदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं दिदमेतेषां बलं भीमाभिरक्षितम्. नयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मभीमाभिरक्षन्तु भवतः सर्व एव हि. दश सञ्जयनहर्षं कुरु वृद्धपितामहाः सिंहनादं विनद्यौ चैशङ्खं दद्मौ प्रतापवान्. दतशङ्काशभीर्यस्य पणवानक गोमुखाः सहसैवाभ्यहन्यन्ता सशब्दस्तु मूलोऽभवत्. ददश्वेतैरहरयुक्ते महन्ते महति सन्दने स्थितौ बाधवः पाण्डवाश्चैव दिव्यौ शङ्खो प्रदद्मतुः. पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौड्रं दद्मो महाशङ्खं भीमकर्मावृक्कोदराः. अनन्तं विजयं राजा कुन्तिपुत्रो युधिष्ठिराः नकुलः सहदेवस्य सुघोषमणिपुष्पकौ गास्यस्य परमेश्वासा शिखण्डि च महारथाः. धृष्टद्युम्नो विराटस्य सात्यकिस्य पराजिताः. द्रौपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रस्य महाबाहु शङ्कान् दद्म पृथक् पृथक्. सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत नभस्य पृथिवीं चैव तुमुलो व्यनुनादयन्. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजाः प्रवृद्धे शस्त्रसम्पादे धनुर्द्यम्य पाण्डवा ऋषिकेशं तदा वाक्यमिदमाह महीपते. अर्जुन उवाच. सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता यावदेतान् निरीक्ष्येऽहं योद्धुकामानवस्थितान्. गैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्स्यमानावेक्ष्येऽहं ययेतेऽत्र समागताः. धार्तराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः. संजय उवाच. एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखता सर्वेषां च महीक्षितामुवाच. पार्थ पश्यैतान् समवेतान् कुरुनिति. तत्र पश्यन् स्थितान् पार्थ पितॄनथ पितामहानाचार्यान् मातुलान् भ्रातृपुत्रपौत्रान् सखिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि. तान् समीक्ष्य स कौन्तेय सर्वाबन्धुन् वसतितान् कृपया पर्याविष्टो विषिदन्नदमब्रवीत्. अर्जुन उवाच. द्रक्ष्वेमं सजनं कृष्ण युयुत्सं समवस्थितं सिदन्ति मम गात्राणि मुखं च परिशिष्यति. वे पुद्वशके शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसृते हस्तात्वशैव परिदह्यते. न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः. निमित्तानि च पश्यामि विपरीतानि केशवा न च श्रेयोनुपश्यामि हृद्वा स्वजनमाहवे. न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च. किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा. येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च दयिमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च. आचार्याः पितरा पुत्रास्तथैव च पितामहाः मातुलाः श्वशुरा पौत्राः शालाः सम्बन्धिनस्तथा. एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतोः किन्नु मही कृते. निनिहत्यधार्तराष्ट्रान्नः कापीति साज्जनार्दना पापमेवाश्रयेदस्मान् हत्वैतानान्ततायिना.